स्कन्धस्थितां भीषणां कन्याभिकरबालखेटविलस धस्ताभिरां सेवितां हस्तैश्चक्रगदा शिखेटविशिखां चापं गुणां तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। परं ब्रह्म स्वरूपिणी ଝଙ୍କଡ଼େ ନିବାସ ସିଂହୋପରି ସ୍ଥିତ ମାତା ଅଷ୍ଟଭୁଜା ବେଶ ଚଣ୍ଡିକା ଧୃତ ଶାରଦା ରୂପ ଜୟ ଜୟ ଦେବୀ ଭଜେ ମା ଜୟ ଜୟ ଦେବୀ ଭଜେ। ଓଁ ଶାରଦା ଦେବୀ बिन्दुले सचन्दन ध्यान पुष्पाञ्जलि समर्पयामि नमः। ओं उत्तिष्ठ पुरुषे किंसपेशि भयं मे समुपस्थितं यदि सख्यम् असख्यं हुं दुर्गे भगवती समय स्वायदं सरला देवी। ओं ह्रीं स्वायदं बिल्लो सरला देवी। ओं ह्रीं स्वायदं भाग्यवती देवी। ओं ह्रीं स्वायदं भगवती देवी। ओं ह्रीं स्वायदं जागृ देवी। ओं ह्रीं स्वायदं वनदुर्गा देवी। ओं सर्वं शरणागत दीनार्थं परित्राणपरायणी सर्वशान्ति हरे देवी नारायणी नमस्तुते। ह्रीं स्वायदं नारायणी देवी। ओं ଶରଣାଗତ ଦୀନାର୍ଥ ପରିତ୍ରାଣ ପରାୟଣୀ ସର୍ବଶକ୍ତି ହରେ ଦେବୀ ନାରାୟଣୀ ନମସ୍ତୁତେ। ଓଁ ह्रीं स्वायदं ନାରାୟଣୀ ଦେବୀ। ହଂସଯୁକ୍ତ ବିମାନସ୍ଥ ବ୍ରାହ୍ମଣୀ ରୂପଧାରିଣୀ କୌସୁମ୍ଭକ୍ଷରିକେ ଦେବୀ ନାରାୟଣୀ ନମସ୍ତୁତେ। ଓଁ ह्रीं स्वायदं ନାରାୟଣୀ ଦେବୀ। ତ୍ରିଶୂଳ ଚନ୍ଦ୍ରାହି ଧରେ ମହାବୃଷଭ ବାହିନୀ ମାହେଶ୍ୱରୀ ସ୍ୱରୂପେଣ ନାରାୟଣୀ ଓଁ ନମସ୍ତୁତେ। ह्रीं स्वायदं ନାରାୟଣୀ ଦେବୀ। ସ୍ୱରୂପେ ସର୍ବେଶେ ସର୍ବଶକ୍ତି ସମନ୍ୱିତେ। ଦେବୀ ପ୍ରପନ୍ନା ହରେ ପ୍ରସିଦ୍ଧ ପ୍ରସିଦ୍ଧ ମାତ ଜଗତୋଖିଲସ୍ୟ ପ୍ରସିଦ୍ଧ ବିଶ୍ୱେଶ୍ୱରୀ ପାହି ବିଶ୍ୱ ତ୍ୱମୀଶ୍ୱରୀ ଦେବୀ ଚରାଚରସ୍ୟ। ଓଁ ह्रीं स्वायदं नारायण देवी। ओम भूर्भुवस्व हस्ते ध्यान पुष्पं गृहीत्वा जगन्नाथादि चतुर्धामुत्तर चिन्तयति। उद्य निरद नील सुन्दर तनु पूर्णेन्दु बिम्बाननं राजीवत बलपत्र नेत्र जुगलं कारुण्यवरां निधिं भक्तानां सकलार्तिनाशन करं चिन्तार्थि चिन्तामणिं वन्दे श्रीपुरुषोत्तमं प्रतिदिनं नीलाद्रिचूडामणिं। गुरुवच जगन्नाथादि चतुर्धामते।